साम्प्रतं प्रेरक इदानीं काव्येषु नाटकं रम्यं तत्र रम्या शकुन्तला तत्रापि च चतुर्थोऽङ्कः तत्र श्लोकचतुष्टयम् इति कश्चन श्लोकः अत्र विषयत्वेन प्रदत्तः अस्ति. अत्रापि विशेषतः तत्र श्लोकचतुष्टयम् इत्ययं विषयः प्राधान्येन अद्य विषयो वर्तते. अत्र तावत् काव्येषु नाटकं रम्यम् इत्यपि कश्चन विषयः भवितुम् अर्हति, तत्र रम्या शकुन्तला इत्यपि कश्चन स्वतन्त्रः विषयशक्यः, तत्रापि च चतुर्थोऽङ्कः इत्यपि विषयः मन्तुमर्हः, एवं तत्र श्लोकचतुष्टयम् इति वर्तते. विशेषतः किञ्चित् उपक्रान्त्यर्थम् इदं कथयितुमिच्छामि. काव्यानां किमर्थं तत्तादृशं प्राधान्यं, शास्त्रं काव्यम् एतयोः मध्ये किं गरीयः इति स्वीक्रियते चेत्, एतयोः तोलना वस्तुतः न कर्तव्या. इन्फर्मेशन् इति यद्वदामः तस्मिन् स्तरे शास्त्रं. सवर्णदीर्घसन्धिनियमज्ञानात् परं तत्र आनन्दः नास्ति, तत्र स्वारस्यं किमपि नास्ति. इको यणचि इति ज्ञानात् परं तत्र विशेषतः ज्ञातव्यं न किमपि वर्तते, तावदेव. परन्तु काव्यानि वयं बहुवारं स्वदमानाः भवामः, पुनः पुनः स्वदामहे च, तत्र तादृशं किञ्चन अमूर्तं सौन्दर्यं काव्येषु भवति, तच्च सौन्दर्यं रसमूलं भवितुमर्हति. किञ्च अत्र काव्यानि काव्येषु नाटकं रम्यम् इत्यस्य काव्यानि कथम् अस्माभिः तथा अनुभूयन्ते इत्युक्ते, अस्माकं पञ्चकोशाः ज्ञायन्ते, अन्नमयकोशः, प्राणमयकोशः, मनोमयकोशः, एवं विज्ञानमयकोशः, आनन्दमयकोशः इतिवत् इति. तत्र आनन्दमयकोशस्य सन्तोषार्थं काव्यानि प्रवृत्तानि, विज्ञानमयकोशस्य तदवरस्य कोशस्य सन्तोषार्थं प्रवृत्तानि शास्त्रादीनि. अतः काव्यस्य तादृशं किञ्चन माहात्म्यं. तत्रापि काव्यानि तावत् दृश्यकाव्यानि, श्रव्यकाव्यानि इति द्वेधा अस्माभिः विभक्तुं शक्यानि. तत्रापि दृश्यकाव्यानां प्राधान्यम् आधिक्येन अस्माभिः मन्यते. नाटकान्तं पाण्डित्यम् इत्यपि च कथ्यते. तत्र दर्शनं, श्रवणं, श्रव्यकाव्यं, श्रवणकाव्यम् अथवा दर्शनकाव्यं, दृश्यकाव्यम् इति स्वीक्रियते चेत्, श्रवणकाव्यं किञ्चित् अधिकसापेक्षं भवति, परन्तु दृश्यकाव्यं तादृशं न. आमन्दमतयः अपि आनन्देन सन्तोष्टुमर्हन्ति दृश्यकाव्यविलोकनावसरे, परन्तु श्रव्यकाव्यावसरे किञ्चित् ज्ञानसापेक्षता भवति इति कारणतः तत्र तानि काव्यानि तथा दृश्यकाव्येभ्यः न विशिष्यन्ते इति कश्चन विषयः. अतः नाटकं रम्यम् इति ततः अस्माभिः ज्ञायते. विशेषतः एवं नाटकम् इत्यत्र न केवलं नाटकं प्रकरणं, भाणः, प्रहसनं, डिमः, व्यायोगः, समवकारः, वीथिः, प्रीति, अङ्कः, ईहा, मृगः इति दशप्रभेदास्सन्ति. तत्र आद्यं नाटकं, प्रधानञ्च नाटकम्, एतेषां सर्वेषामपि नाटकत्वेनैव कदाचित् प्रयोगः अपि क्रियते, अतः प्राधान्येन नाटकमिति गृहीतं. परन्तु सर्वमपि अन्तर्भाव्य तन्नाटकम् अत्र प्रवर्तते. किञ्च तत्र नाटकेषु किं रम्यम् इति अस्माभिः स्वीकृतं चेत्, तत्र नाटकेषु श्रीमतः कालिदासस्य कविकुलगुरोः कालिदासस्य शाकुन्तलनाटकम् अत्यन्तं रम्यम् इति विद्वद्भिः विदितं, लोकेन प्रथितं विदितञ्च. शाकुन्तलनाटकस्य तादृशं किञ्चन वैशिष्ट्यं वर्तते. विशेषतः दुष्यन्तशकुन्तलयोः सः प्रेमप्रसङ्गः अस्माभिः महाभारते मूलव्याख्यानं मूलभागः ज्ञायते. अत्र तावत् तदेव मूलं समाश्रित्य श्रीमता कालिदासेन प्रतिभालतया सा कथा विशेषतः भूषिता वर्तते. एवञ्च तत्रापि च चतुर्थोऽङ्कः इत्यस्ति. तत्रापि च चतुर्थोऽङ्कः इत्युक्ते सप्त अङ्काः शाकुन्तले नाटके वर्तन्ते. तत्र चतुर्थाङ्कः अत्यन्तं रम्यतमः इति वा इति विशेषः. पुनः तत्र चतुर्थाङ्कः यः वर्तते तस्मिन्नपि श्लोकचतुष्टयं, चत्वारः श्लोकाः सन्ति, ते श्लोकाः विशिष्टाः इति अत्र कथनम्. अत्र
चतुर्थोऽङ्कः किमर्थं विशिष्टः इति प्रश्ने सति चतुर्थोऽङ्कः यः वर्तते तत्र पूर्वेषु अङ्केषु कश्चन कथाः अग्रे सारिताः भवन्ति, विशेषतः राज्ञः वनं प्रति आगमनसर्गः, आगमनस्य अङ्कः, ततः परं विदूषकेन सह कतिचन प्रसङ्गाः, तृतीय अङ्के तया शकुन्तलया सह प्रेमप्रसङ्गाः इत्यादिकं सर्वं वर्णितम्। चतुर्थ अङ्के वस्तुतः तत्र आश्रमं प्रति दुर्वाससः आगमनं, शापप्रसङ्गः, पुनः यद् नाटकस्य अत्यन्तं जीवातुभूतं वर्तते अङ्गुलीयकं तद्विषयकं शाप प्रसञ्जनम् अत्रैव वर्तते इति विशेषः। अनन्तरम् आश्रमे काश्यपमहर्षिः नासीत्, स च महर्षिः तस्मिन्नेव काले तस्मिन्नेव अङ्के समागतः। एवञ्च शकुन्तलायाः अत्यन्तं प्रीतिपात्रयोः सख्योः वियोगः अपि अत्रैव भवति, आश्रमात् विश्लेषः अपि अस्मिन्नेव अङ्के वर्तते। प्रीतिस्वारस्य स्वारस्यस्य सर्वस्वं विज्ञातुं यदि कश्चन अङ्कः वर्तते, विश्लेषसमये दुःखं प्रीति सर्वस्वम् अवगन्तुं यदि कश्चन अङ्कः अभिज्ञानशाकुन्तले वर्तते इति यदि वर्तते तर्हि सः अङ्कः चतुर्थाङ्कः एव। पतिगृहं प्रति प्रेषणम् अस्मिन्नेव अङ्के वर्तते। तदवसरे चत्वारः इमे श्लोकाः प्रवृत्तास्सन्ति, चत्वारः श्लोकाः तत्र पुनः तत्र श्लोकचतुष्टयम् इत्युक्ते चत्वारः श्लोकाः क्रमशः सन्ति इति न, चत्वारः श्लोकाः शार्दूलविक्रीडितवृत्तेन निबद्धास्सन्ति। तत्र षष्ठः श्लोकः यास्यत्यद्य शकुन्तलेति हृदयं संस्पृष्टमुत्कण्ठया इति श्लोकः। तदनन्तरं पातुं न प्रथमं व्यवस्यति जलं युष्मास्वपीतेषु या इति आनन्तरश्लोकः। ततः परम् अस्मान् साधु विचिन्त्य संयमधनान् इति ततः परतर श्लोकः। अन्तिमः श्लोकः शुश्रूषस्व गुरून् कुरु प्रिय सखी इति वर्तते। तत्र तत्र श्लोकचतुष्टयं किमर्थम्, एते एव श्लोकाः किमर्थं प्रसिद्धाः, अत्र एते श्लोकाः प्रसिद्धाः खलु, एते श्लोकाः केन प्रोक्ताः, कान् प्रति प्रोक्ताः इत्यादिकम् अस्माभिः विचार्यते चेत् एते श्लोकाः चत्वारः श्लोकाः सर्वेपि श्लोकाः काश्यपऋषिणा प्रोक्तास्सन्ति। काश्यपऋषिणा एते श्लोकाः प्रसिद्धाः खलु, एवमेव अस्माकं संस्कृतवाङ्मये अन्येपि बहवः सर्गाः प्रसिद्धाः, बहवः काव्यघट्टाः रसघट्टाः प्रसिद्धाः, सः पूर्णतः काव्यबन्धः एव प्रसिद्धः भवति। किञ्चित् उदाहर्तव्यं चेत् अयोध्याकाण्डे रामायणे कच्चित् सर्गः इति कश्चन सर्गः अस्ति, सर्वस्यापि श्लोकस्य आदौ कच्चित् इत्येव शब्दः प्रयुक्तः भवति, अतः तस्य नाम कच्चित् सर्गः इत्येव प्रथितम्। एवञ्च अरण्यकाण्डे रावणः यदा सीताम् अपजहार तदवसरे अपहरणात् पूर्वं सा सीता आत्मानं निवेदयति, आत्मानं प्रख्यापयति, तत्तादृशी अहं सीता रामम् अनुव्रता इति, अहं राममनुव्रता इति बहुवारं तेषु सर्गेषु तत्र आयाति। एवञ्च बालकाण्डे विश्वामित्रः यदा श्रीरामः प्रेष्यताम् इति निवेदयते तदवसरे दशरथः बहुधा कथयति नरामं नेतुमर्हति, नरामं नेतुमर्हति इति सः प्रतिपादयति। एवञ्च अयोध्याकाण्डे एव नाराजके जनपदे इति श्रीरामस्य वनगमनात् परं भरतस्य आगमनात् पूर्वम् पुनः पितुः दशरथस्य वियोगात् परम् अयोध्यास्थितिं पश्यता श्रीमता वसिष्ठेन ते श्लोकाः प्रोक्तास्सन्ति। एवं ते भागाः तथैव प्रसिद्धाः भवन्ति, तद्वत् अत्रापि ते श्लोकाः केनचित् समेन जनेन ऋषिणा प्रोक्ताः अत्र प्रसिद्धास्सन्ति। तत्र आदिमश्लोकः यास्यत्यद्य शकुन्तलेति हृदयम् इति श्लोकः, यास्यत्यद्य शकुन्तलेति हृदयम् इति श्लोकः साक्षात् शकुन्तलायाः आश्रमात् पतिगृहं प्रति दुष्यन्तस्य राजगृहं प्रति प्रेषणावसरे
कण्वेन प्रोक्तः कण्व इत्यपि नामान्तरं काश्यपस्य कण्वेन प्रोक्तः श्लोकः अत्र विशेषतः प्रथमः श्लोकः स्वयमेव कण्वमहर्षिणा काश्यपेन कथ्यते द्वितीयः श्लोकः प्रकृतिमाश्रित्य कथ्यते तरून् आश्रित्य तृतीयः श्लोकः दुष्यन्तम् अभिप्रेत्य शाङ्घरवेण प्रोच्यते अनन्तरं द्वारा प्रोच्यते अनन्तरं शकुन्तला एव चतुर्थश्लोके उद्दिष्टा सा एव तत्र उच्यते इदानीं यास्यत्यद्य शकुन्तलेति हृदयं संस्पृष्टमुत्कण्ठया कण्ठस्तम्भितबाष्पवृत्तिकलुषः चिन्ताजडं दर्शनं वैक्लव्यं मम तावदीदृशमिदं स्नेहादरण्यौकसः पीड्यन्ते गृहिणः कथन्नु तनया विश्लेषदुःखैर्नवैः इति अत्र प्रथमं पद्यं शार्दूलविक्रीडितवृत्तनिबद्धं पद्यम् अद्य शकुन्तला यास्यति इति हृदयं संस्पृष्टम् उत्कण्ठया कण्ठः स्तम्भितबाष्पवृत्तिकलुषः दर्शनं चिन्ताजडं वैक्लव्यं मम तावदीदृशमिदं स्नेहात् अरण्यौकसः पीड्यन्ते गृहिणः कथन्नु तनया विश्लेषदुःखैर्नवैः इति अत्र स्वरसः अर्थः अन्तर्गर्भितः पतिगृहम् अद्य यास्यति शकुन्तला इति कारणतः इति हेतोः मम हृदयं संस्पृष्टम् उत्कण्ठया गद्गदित इति शब्दः प्रयुज्यते संस्कृतस्यैव शब्दः हृदयम् उत्कण्ठया संस्पृष्टं तेन सह युक्तं वर्तते कळवळ इति कन्नडे कश्चन प्रयोगः क्रियते कळवळ कुळगागिदे इति अर्थः एवं कण्ठः स्तम्भितबाष्पवृत्तिकलुषः अळु तानागि उक्कि वर्ता इदे इति वयं कथयामः तथा कण्ठः स्तम्भितबाष्पवृत्तिकलुषः एवं दर्शनं चिन्ताजडं वर्तते वैक्लव्यं मम तावदीदृशं स्नेहादरण्यौकसः तत्र कण्ठः स्तम्भितबाष्पवृत्तिकलुषः इत्यस्ति अत्र बाष्पवृत्तिकलुषः इत्युक्ते यदा उत्कण्ठापूर्वकं स्मर्यते यत्किञ्चित् तदवसरे स्वयं बिक्कि अळुवुदु इत्यादि प्रयोगाः क्रियन्ते स्वयं नेत्राणि जलेन आवृतानि भवन्ति अत्र कण्ठः अपि तादृशः सद्यः सम्पन्नः एवं दर्शनं चिन्ताजडं दर्शनमपि चिन्तया आक्रान्तम् आवृतं वर्तते पुनः वैक्लव्यं विक्लवता मम तावदीदृशम् इदं स्नेहादरण्यौकसः अहम् अरण्ये भवामि आरण्यकः तापसः ऋषिः अस्मि तत्तादृशस्य मम अत्र एवं मम हृदयं मम भावाः विक्लवतां गताः अहं स्वयं विक्लवतां गतः अस्मि गृहिणः ये गृहस्थाः भवन्ति ये नागराः भवन्ति तेषां तनया विश्लेषदुःखैः नाम पतिगृहप्रेषणावसरे पुत्र्याः कथं ते पीडिताः कथन्नु पीड्यन्ते इति स्वयं महर्षिः कथयति अत्र अस्मिन् पद्ये वैशिष्ट्यं किम् इत्युक्ते सा शकुन्तला कण्वस्य काश्यपस्य साक्षात् पुत्री न सा पोषितपुत्री मेनकविश्वामित्रयोः सा पुत्री कदाचित् काश्यपेन प्राप्ता आश्रमम् आनीता अत्यन्तं प्रेम्णा सा पुत्री पोषिता औरस्य पुत्री न सा या पुत्री पोषिता भवति आश्रमादिषु तस्याः विषये विशेषप्रेम भवति इति कश्चन कविसमयः अथवा कश्चित् परम्परा वर्तते बहुभिः अपि इदम् उच्चार्यते एवम् अत्रापि एवं यः आश्रमे वर्तते जितेन्द्रियः यः अस्ति यस्य सर्वम् अपि समम् अत्र सर्वमपि समम् इति किमर्थम् उच्यते पुनः अरण्यौकसः इति किमर्थम् उच्यते इत्युक्ते समं पश्यन् हि सर्वत्र समवस्थितमीश्वरम् इति भगवद्गीतायाम् अनन्तरं सर्वत्र समदर्शिनः इत्यादिषु स्थलेषु सम इति शब्दः
कश्चन समदर्शी इत्यत्र समशब्दः प्रयुक्तः. अयमपि काश्यपऋषिः समदर्शी वर्तते. समदर्शी इत्यस्य कः अर्थः इत्युक्तौ, यत्किञ्चन भवतु, यत्किञ्चित् भवतु, तरुर्भवतु, नदी भवतु, पर्वतः भवतु, उटजं भवतु, प्राणिनः सन्तु, लता वास्तु, कुसुमानि वा सन्तु, सर्वत्रापि सः समं पश्यति. समं पश्यति इत्युक्ते ईक्वलि पश्यति इति न अर्थः, सर्वत्रापि समं पश्यति इत्युक्ते ब्रह्म पश्यति इत्यर्थः. सर्वत्रापि विद्यमानं ब्रह्म पश्यति इति. एवम् अयमपि महर्षिः काश्यपः सर्वत्रापि समदर्शी, परन्तु किञ्चिदत्र तादृशोऽपि महर्षिः किञ्चित् विक्लवतां गतः. अत्र स्वारस्यं किम् इत्युक्ते, एतत् सर्वं सः न जनयन्नस्ति, तत् स्वयं जायमानमस्ति इति विशेषः. माडतिरोदल्ल, स्वयम् आप्तिरोदु इति वदामः. अत्र विशेषतः कण्ठस्य, हृदयस्य, पुनः दर्शनस्य च वर्णनं कृतमस्ति. पुनः एतेषां स्वयम् अन्तःसम्बन्धोऽपि कश्चन अत्र अन्तर्निहितः अस्ति. कथमित्युक्ते, अत्र बाष्पवृत्ति इति कश्चन शब्दः, इतोपि अत्र विशेषः एतेषु चतुर्षु अपि पद्येषु वृत्तिशब्दः प्रयुक्तः अस्ति. वृत्तिः वर्तनं, वृत्तिवर्तने इति धातुः, सः शब्दः चतुर्धा अत्र प्रयुक्तः. तदपि स्वरसम् अग्रे पश्यामः. अत्र बाष्प इति शब्दः प्रयुक्तः, अत्र अश्रु इति शब्दः न प्रयुक्तः. बाष्पशब्दस्य किं स्वारस्यं, किं सौन्दर्यम् इत्युक्ते, अत्र तस्य वैशिष्ट्यं किम् इत्युक्ते, नेत्रम् आवृत्य अन्तः यद् जलं स्थितं भवति तद् बाष्प. बहिः पतितं चेत् तत्र अश्रु इति प्रयोगः क्रियते. यज्जलम् अन्तरेव तिष्ठति यच्च नागतं बहिः, तज्जलं बाष्पशब्देन प्रयुज्यते. तज्जलं पुनः पतितं चेत् तस्य अश्रु इति, अश्रुपातः, अश्रुतर्पणम् इत्यादि शब्दाः अस्माभिः ज्ञायन्ते. एवम् अत्रापि बाष्पशब्दः इति, बाष्पशब्दः प्रयुक्तः. बाष्पं नेत्रयोः ऋषेः, काश्यपस्य नेत्रयोः अन्तः परितः, दृष्टिं परितः आवृतमस्ति इति कारणतः यद् दर्शनमस्ति तदपि दर्शनं परिपूर्णं नास्ति. पूर्णतः तद् बाष्पावृतं तद् दर्शनं, चिन्ता जडं दर्शनं तत् समुत्पन्नमस्ति इति कारणतः सः विक्लवताङ्गतः इति अत्र विशेषः. किञ्च अत्र यास्यत्यद्य इत्यत्र या धातुः प्रयुक्तः अस्ति, या प्रापणे इति धातुः. किं तत्र गमलृधातुः गच्छत्यद्य अथवा व्रजत्यद्य इत्यादि प्रयोगाः अपि शक्याः आसन्. अद्य यास्यति इति प्रयोगः किमर्थम् इत्युक्ते, एतावत्पर्यन्तम् एतद्देशवर्तिनी शकुन्तला आसीत्, आश्रमदेशवर्तिनी आसीत्, इतः परम् इयमेव शकुन्तला सा तत्र प्राप्नोति. यास्यति इत्युक्ते प्राप्नोति, या प्रापणे प्राप्नोति, पतिगृहं प्राप्नोति, इतः परं तस्याः आगमनं क्वचित्कं भवितुमर्हति इति अत्र अभिप्रायः. सा तत्र प्राप्ता चेत् सा तस्य कुलस्य धनम् इतः परम्. अतस्तावत् इतः परं सा इतो याता, अद्य याता सा शकुन्तला तत्कुलस्य धनम् इतः परम् अत्र न भवति इति अत्र स्वारस्यम्. किञ्च अयं जितेन्द्रियः वैक्लव्यं गतः इति अस्ति खलु, वैक्लव्यं गतः. एते गृहिणः नगरेषु ये भवन्ति तेषां स्वयम् औरस्य पुत्री तिष्ठतु तावत्, इदानीम् अनुस्रियतां, तद् म्यूट् अभवत्, इदानीं सम्यक् जातम्. अनुवर्तयामि आमाम्. इति एतावदस्य सौन्दर्यमस्ति. विश्लेषः नाम विभागः इत्यर्थः. तनया विश्लेषः नाम पुत्री विश्लेषः नाम पुत्र्याः विभागः नाम वियोगः. तेन यद्दुःखं जायते तद्दुःखं तनया विश्लेषदुःखं, तच्च नवं दुःखम् एकवारमेव जीवने आयाति. तेन दुःखेन गृहिण्यः, गृहिणः, गृहे गृहमस्ति इति गृही, गृहिणः कथं पीड्यन्ते इति अत्र अत्र स्वारस्यम्. इतोपि अत्र किमर्थमिदं पद्यम् अस्माभिः तथा इष्यते, श्लोकचतुष्टये आद्यं पद्यमिदं कथं सम्पन्नम् इत्युक्ते,
अत्र शकुन्तला केवलं निमित्तं, यथा भगवद्गीतायाम् अर्जुनः निमित्तं तद्वदत्रापि शकुन्तला निमित्तं, सर्वेपि वधूजनाः अत्र निमित्तं, काश्यपस्थानीयाः सर्वेपि पितरः अत्र पितरः अथवा तत्स्थानीयाः ज्येष्ठाः अत्र सर्वेपि अत्र उद्दिष्टास्सन्ति. तेन कारणेन अस्माभिः अवगम्यते सर्वदापि इदं पद्यं सर्वहृदयसन्तोषकं सर्वहृदय ग्राहकमिति अवगम्यते. इदानीम् अग्रिमं पद्यं वयम् अत्र पश्यामः. विशेषतः आत्मनः सम्बन्धः शकुन्तलया सह यः वर्तते सः सम्बन्धः अत्र काश्यपेन प्रथमपद्ये प्रोक्तः अस्ति. इदानीं पातुं न प्रथमं व्यवस्यति जलम् इति पद्यं, युष्मास्वपीतेषु या नादत्ते प्रियमण्डनापि भवतां स्नेहेन या पल्लवम् आद्येव कुसुमप्रवृत्तिसमये यस्याः भवत्युत्सवः सेयं याति शकुन्तला पतिगृहं सर्वैरनुज्ञायताम्. अत्र पातुं न प्रथमं व्यवस्यति जलम् इत्यत्र विशेषतः प्रथमं तत्र आश्रमपरिसरे लताः तरवः पुनः कुसुमानि एतत् सर्वं सहजमेव आश्रमपरिसरे भवत्येव. तत्र काश्यपः आदौ उपक्रान्तिवाक्यत्वेन कथयति, भोः भोः सन्निहितदेवताः तपोवनतरवः इति सम्बुद्ध्य कथयति सन्निहितदेवताः. एवं प्रयोगः अथवा एवं दृष्टिः भारतीयवाङ्मये भारतीयजीवनपरम्परायामेव शक्यते, अन्यत्र कुत्रचिदपि प्रायः दुर्लभम् इति अहं चिन्तयामि. भोः भोः सन्निहिततरवः तत्रापि दृश्यते, भवन्तोपि सन्निहितदेवताः तपोवनतरवः इति प्रयोगः अत्र अस्ति. अत्र सन्निहितदेवताः नाम सन्निहितशब्दः सान्निध्यार्थकः, आश्रमसन्निहितदेवताः तथा ते सम्बुद्धाः सन्ति इति विशेषः. तपोवनतरवः, तपोवनस्य ये तरवः वृक्षाः लताः इमे सर्वेपि अत्र ग्रहीतुं शक्याः. पातुं न प्रथमं व्यवस्यति जलं युष्मास्वपीतेषु या यत्तदोः सम्बन्धः, अत्र प्रथमपङ्क्तौ या शब्दः या इति शब्दः वर्तते, अन्ते सेयं याति शकुन्तला इत्यत्र सा इति शब्दः वर्तते. या पातुं न प्रथमं जलं व्यवस्यति भवतां सर्वेषां तरूणां जलसेकपर्यन्तं, जलसेकानन्तरमेव या प्रत्यहं जलं सेवते स्म, अथवा भवतां जलसेकः नास्ति चेत् या स्वयं जलं न सेवते स्म, सा शकुन्तला इति अर्थः. जलं प्रथमं पातुं न व्यवस्यति, प्रथमं पाययितुं या व्यवस्यति सा शकुन्तला. एवञ्च या नादत्ते प्रियमण्डनापि भवतां स्नेहेन या पल्लवं, या शब्दः पुनरागतः. पल्लवं नाम किसलयम् इति वयं वदामः. स्नेहेन प्रियमण्डनं, प्रियमण्डन इति शब्दः अस्ति. मण्डनं नाम अलङ्कारः, अलङ्कृतिः इति अलङ्कारः, मेकप् इत्यादिकम् उच्यते खलु तदेव. प्रियं मण्डनं यस्याः, सा प्रियमण्डना नाम स्वयं सा स्त्री अस्ति, सा कन्यका यौवनावस्थापन्ना वर्तते, सा शकुन्तला अलङ्कारम् इच्छति स्वभावतः, परन्तु भवतां किसलयेषु अत्यन्तं प्रीतिः, पल्लवेषु प्रीतिरस्ति इति कारणतः सा स्नेहेन न आदत्ते तस्य अवचयनं न करोति स्म, या न करोति सा शकुन्तला. एवम् आद्येव कुसुमप्रसूतिसमये यस्याः भवत्युत्सवः, तत्र कुसुमप्रवृत्तिसमये इत्यपि कश्चन प्रयोगः पाठान्तरे दृश्यते, भवतु नाम आद्ये वः कुसुमप्रसूतिसमये, वः भवतामित्येव अत्र अभिप्रायः अथवा युष्माकमिति वा, कुसुम प्रथम किसलयेषु प्रथमपुष्पोद्गमावसरे यस्याः स्वयम् उत्सवः भवति, पुत्रोत्सवः इति कश्चन प्रयोगः अस्माभिः ज्ञायते, तद्वत् यस्याः स्वयं सन्तोषः पुत्रोत्सवतुल्यः सन्तोषः जायते भवतां कुसुमप्रसूतिसमये, सा शकुन्तला, सा सेयं याति शकुन्तला पतिगृहं
सर्वैः अनुज्ञायतां सर्वेपि अनुमन्यन्ताम् इति अत्र निवेदनम्। अत्र पल्लवं पल्लवस्य अलङ्कारः कथम् इति प्रश्नः कश्चन स्यात्। पूर्वं तावत् इदानीं तावत् बहूनि आभरणानि सन्ति, अलङ्काराः प्रवर्तन्ते, परन्तु पूर्वं पूर्वं तमालकिसलयानि इति तमालवृक्षस्य चिगुरु इति वयं वदामः पल्लवानि, तानि पल्लवानि अलङ्कारसाधनत्वेन स्त्रीभिः आद्रियन्ते स्म इति विशेषः। एतस्य उल्लेखः हर्षचरिते श्रीमता बाणभट्टेनापि तृतीयोच्छ्वासे कृतः। श्रीकण्ठदेशवर्णनावसरे तत्र विद्यमानाः स्त्रियः एवं धरन्ति स्म इति, अलकप्रतिबिम्ब बिम्बान्येव कपोलतलगतान्या अक्लिष्टाः श्रवणावतंसाः पुनरुक्तानि तमालकिसलयानि इति अत्र उच्यते। तमालकिसलयानि तथा प्रयुज्यन्ते स्म प्रयुज्यन्ते स्म अलङ्कारसाधनत्वेन इति। सामान्यतः अत्र किमर्थम् एतानि त्रीणि एव स्वीकृतानि, आदौ जलपानं, द्वितीयम् अलङ्कारः, तृतीयं कुसुमप्रसूतिः, इदमेव एतत् त्रितयमेव किमर्थम् आश्रितम् इत्युक्ते जलपानम् अत्यन्तं प्राथमिकम्, अपेक्षितं, तद्विना जीवनमपि न शक्यते, तत्तादृशमपि सा परित्यजति स्म इति विशेषः। तत्तादृशमपि आदौ सा प्रवर्तयति स्म, न तस्मिन् न प्रवर्तते स्म इति विशेषः। द्वितीयम् अलङ्कारः, या काचन स्त्री भवतु, तस्याः या काचन वधूः स्यात्, तस्याः अलङ्कारः नाम स्वयम् इष्टः विषयः भवति। का वा स्त्री अलङ्कर्तुं स्वात्मानं नेच्छति, सर्वस्याः अपि स्त्रियः अलङ्कारः इष्टः एव भवति, सा तादृशमपि अलङ्करणं परिहाय वर्तते स्म, कारणं पल्लवेषु तस्याः प्रीतिः अनन्यसाधारणा आसीत् इति। अन्यसाधारणा न, अनन्यसाधारणा। एवम् उत्सवः इति कश्चन उत्सवः नाम तरूणां कुसुम तरूणां सस्यानां वा कुसुमप्रवृत्तिसमयः यः भवति, प्रसूतिसमयः, सः यः उत्सव सर्वस्यापि यस्य कस्यापि पुत्रोत्पत्तिः स्यात्, कुसुमप्रसूतिः स्यात्, प्रसूनं यत्र यत्र प्रवर्तते तत्र उत्सवः निश्चयेन भवत्येव। सन्तोषः, उत्सवशब्दः सन्तोषपर्यायत्वेन अपि अत्र प्रयुक्तः अस्ति, सः तत्तादृशः उत्सवः। एषः उत्सवः शकुन्तलया आत्मौपम्येन दृष्टः इति अत्र विशेषः। एवम् एतादृशी शकुन्तला, प्रकृत्या सा या अनन्यसाधारणजीवनं विहितवती, तत्तादृशी शकुन्तला साम्प्रतं पतिगृहं याति, सेयं याति शकुन्तला, आहा अद्भुतं, सेयं याति शकुन्तला पतिगृहं सर्वैः अनुज्ञायतां सर्वैः भवद्भिः, नाम भो भो तरवः इति अत्र पूर्वं सम्बोधनं विहितं खलु, सन्निहितदेवताः तपोवनतरवः इति वनस्पतितरवः, ते देवाः तरवः अत्र निवेद्यन्ते। घोषणा उद्घोषितव्या, एकनिमिषाभ्यन्तरे एतद् विघट्यते, समाप्यते तन्त्रांशः, पश्चात् पुनः लिङ्क् तद् नुद्यतां। प्लीज् क्लिक् आन् द लिङ्क् अगेन् आफ्टर् द मीटिङ्ग् गेट्स् ओवर् नौ। कण्टिन्यू प्लीस्। समालं तत्र समालं नाम एतदेव इति इदानीं प्राप्तं, पुष्पम्। ओहोहो एवम्, इदानीम् अहम् अनुवर्तयामि वा? अनुवर्तय तावत् तावत्पर्यन्तम्। आमाम्, इदानीम् आहत्य द्वितीयमपि पद्यम् अवसितं वर्तते। अनुवर्तये। हरि ओम्, इदानीं तृतीयं पद्यं, द्वितीयं पद्यम् अवसितं, पातुं न प्रथमं व्यवस्यते जलं युष्मा स्वपीतेषु या, तत् पद्यं सम्पन्नं। तत् सेयं याति शकुन्तला, यत् एतदोः अत्र किञ्चित् वैशिष्ट्यं नाम
सर्वनाम्नां यत्तदोः नित्यसम्बन्धः इत्यस्ति. तत्र या एतादृशी सा शकुन्तला, सा इति शब्देन सः सर्वः अपि आकारः, सः सर्वः तच्छब्दस्य पूर्वपरामर्शकत्वम् अस्माभिः ज्ञायते. सः गच्छति इत्युक्ते पूर्वं कश्चन अंशः विहितः एव स्यात् अथवा उद्दिष्टः स्यात्. सः देवदत्तः, सः क्रीडति इत्युक्ते सः देवदत्तः इत्याकारकज्ञानम् अस्माकं स्यात्. इदानीं सः गच्छति इत्युक्ते अस्माकं बोधः भवति, सः देवदत्तः इत्युक्ते यद्यद् अस्माभिः अवगतं तत्सर्वमपि अवगम्यते. एवं सेयं याति शकुन्तला पतिगृहं सर्वैरनुज्ञायताम् इत्यत्र तत्तादृशी शकुन्तला इदानीं गच्छति इत्यर्थः. तदनन्तरम् अत्र सेयं याति विशेषतः सङ्गीतज्ञाः ये भवन्ति ते इदम् अवगच्छन्ति. सेयं याति इत्यत्र सा इयं याति इत्यत्र विशेषतः स्वरसञ्चारं रागसञ्चारं विशेषतः कुर्वन्ति. तदवसरे सः भावः पूर्णतः अस्मासु सङ्क्रान्तः भवति. ते स्वरसञ्चारेणापि एतं भावं वर्णयन्ति. संस्कृतकाव्यलोकेषु, संस्कृत काव्यसन्ध्यासु एतादृशम् अस्माभिः विलोक्यते. इदानीं तृतीयं पद्यं वयं प्रविशामः. अस्मान् साधु विचिन्त्य संयमधनान् उच्चैः कुलं चात्मनः त्वय्यस्याः कथमप्यबान्धवकृतां स्नेहप्रवृत्तिञ्च ताम् सामान्यप्रतिपत्तिपूर्वकमियं दारेषु दृश्या त्वया भाग्यायत्तमतः परं न खलु तद्वाच्यं वधू बन्धुभिः इति तृतीयमिदं पद्यं. पूर्वोक्तदिशा इदं पद्यं उपदेशात्मकं, परन्तु उपदेशः कस्मै इत्युक्ते राज्ञे शाङ्घरवः इति अत्र पूर्वम् अस्माभिः तत्रैव पद्यात् पूर्वं ज्ञायते. काश्यपः कथयति, शाङ्घरव इति त्वया मद्वचनात् स राजा शकुन्तलां पुरस्कृत्य वक्तव्यः. शकुन्तला विषये सः राजा वक्तव्यः, पुरस्कृत्य वक्तव्यः इत्यस्ति. तथा शाङ्घरवः आज्ञापयतु भगवान् इति निवेदयते, तदा इदं पद्यं प्रवृत्तम्. तदवसरे शकुन्तलया सह पतिगृहं प्राप्ता शकुन्तला इति मत्वा तावत्पर्यन्तं कथा अग्रे प्रवृत्ता अस्ति. इदानीम् अस्मान् साधु कथं शकुन्तलया सह भवता भाव्यम् इति सः कथयति. अस्मान् साधु विचिन्त्य संयमधनान् इति एकः भागः, उच्चैः कुलञ्च आत्मनः द्वितीयः अभिप्रेतः अंशः, ततः परं त्वय्यस्याः कथमप्यबान्धवकृतां स्नेहप्रवृत्तिञ्च ताम् तृतीयः अंशः, सामान्यप्रतिपत्तिपूर्वकमियं दारेषु दृश्या त्वया भाग्यायत्तमतः परं न खलु तद्वाच्यं वधूबन्धुभिः इति सामान्यः कश्चन अंशः. अत्र अस्मान् साधु विचिन्त्य, इदानीं वक्ता कः? स्वयं काश्यपः, भगवान् ऋषिः. उद्दिष्टः कः? राजा दुष्यन्तः, चक्रवर्ती. वक्ता इदानीं निवेदयति कः? तत्र शार्ङ्गर्वः. कस्याः विषये निवेदयति? शकुन्तलायाः विषये निवेदयति. शकुन्तलायाः दुष्यन्तस्य च कः सम्बन्धः? दाम्पत्यसम्बन्धः, गान्धर्वविवाहेण विवाहसम्पन्नः. इदानीं वधूकुलतः किञ्चित्तु वक्तव्यमेव भवति. सः कश्चन संस्कारः, किञ्चन निवेदनं तु तेन ऋषिणा कृतः अस्ति. साधु विचिन्त्य अस्मान् सर्वान्, अस्मान् इत्युक्ते अत्र अस्मच्छब्दः सर्वार्थपरिग्राहकः भवति. नाम आश्रमस्य जनान्, शकुन्तलां, पुनः अत्र शकुन्तलया सह शार्ङ्गरवः, शारद्वतश्च राज्ञः सान्निध्यं प्रापयितुं गौतमी च गच्छन्ति खलु, ते सर्वेपि अस्मान् साधु विचिन्त्य सज्जनान् अथवा योग्यान् विचिन्त्य संयमधनान्, संयमधनान् इति कश्चन प्रयोगः कृतः. श्रीमतः कालिदासस्य अयं प्रयोगविशेषः बहुत्र दृश्यते. रघुवंशेपि सः तपोधनान्, मानधनान् इत्यादि प्रयोगान् कुरुते. एवम् अत्रापि संयमधनान् इति प्रयोगः कृतः. विशेषतः आश्रमे ये भवन्ति तेषां धनं नाम संयमः, संयमः संयमः धनं, येषां ते संयमधनाः तान् संयमधनान् इति बहुव्रीहि समासः. अस्मान् संयमधनान् साधु विचिन्त्य उच्चैः कुलञ्च आत्मनः,
इदानीं स्वस्य भवतः कुलं सामान्यकुलं न क्षात्रकुलं क्षात्रकुलं तच्च कुलम् उच्चैः विचिन्त्य. अत्र उच्चैः इत्युक्ते वयं सामान्यतः सद्यः व्यवहारे उच्चैः गच्छति, नीचैः गच्छति, शनैः क्रीडति इति वयं वदामः खलु, तथा अत्र प्रयोगः न. उच्चैः इत्युक्ते श्रेष्ठस्थले कुलं मत्वा इत्यर्थः. वस्तुतः कुलमेव तादृशमस्ति, उच्चैः कुलञ्च आत्मनः, आत्मनः कुलम् उच्चैः वर्तते इति. अत्र चकारः पादपूरणार्थकः न, अत्र चकारः समुच्चय अर्थसमुच्चायकः. आत्मनः त्वयि अस्याः कथमपि अबान्धवकृतां स्नेहप्रवृत्तिञ्च तां विचिन्त्य. पूर्वं विचिन्त्य इति शब्दः अस्ति, सः पुनः आवर्तनीयः. अस्याः नाम अस्याः शकुन्तलायाः कथमपि, कथमपि सम्पन्ना स्नेहप्रवृत्तिः अबान्धवकृता इति. नाम इयं बन्धुः न, नाम तृतीयाङ्के शाकुन्तले अत्रैव दुष्यन्तस्य वनविहारसमये शकुन्तलया सह यत् प्रेमसम्पन्नं तद् अबान्धवकृतम् अथवा सः प्रवृत्तिः, स्नेहप्रवृत्तिः अबान्धवकृता वर्तते. अबान्धवकृतां स्नेहप्रवृत्तिञ्च विचिन्त्य, विचिन्त्य वर्तस्व इति अत्र निवेदनम्. अत्र किं स्वारस्यं नाम, इदानीम् इयं शकुन्तला साक्षात् पतिगृहं गच्छति. तदवसरे तत्र किं प्रवर्तते, कथं भवति इत्यादि वक्तुं न शक्यते. किञ्च इयमेव गत्वा निवेदयति चेत् अथवा काचित् गौतमी निवेदयते चेत् तस्य माहात्म्यम् अल्पं भवति. परन्तु काश्यपः कश्चन ऋषिः शकुन् दुष्यन्तस्यापि शास्ता समग्रराज्यस्य सः पुरोहितस्थाने विद्यमानः आदिशति चेत् तस्य माहात्म्यम् अधिकम् इति कारणतः अग्रे कथा तथा प्रवृद्धा. नास्ति चेत् या काचित् स्त्री गत्वा कञ्चित् राजानम् अहम् एवं भवता वृता पूर्वं परिगृहीता आसम्, इदानीम् अहं ग्रहणीया इति निवेदयते चेत् को वा राजा न क्रुध्यति तस्यै. सर्वेपि क्रुध्यन्ति खलु, तद्वदत्रापि तथा भवितुमर्हति इति स्वयं काश्यपः सन्देशं प्रयच्छति इति विशेषः. अबान्धवकृतां स्नेहप्रवृत्तिं तां विचिन्त्य, अस्याम् एवम् अबान्धवकृतां प्रवृत्तिं ज्ञात्वा. इतोपि एकः अर्थः शक्यते, कः इत्युक्ते गौतमी, अनसूया, प्रियंवदा, शाङ्गरवा, शारद्वतः अथवा काश्यप स्वयं, एकेपि तत्र दुष्यन्तस्य सान्निध्ये तत्र राजगृहे न भवन्ति. केवलम् इयमेव शकुन्तला एकाकिनी इतः परं भविष्यति. सा अबान्धवकृता स्नेहप्रवृत्तिः भवितुमर्हति अस्याः तस्मिन् काले, अतः तामपि विचिन्त्य इत्यपि अर्थः शक्यते. तां विचिन्त्य वर्तस्व इति अत्र अध्याहर्तव्यम्. अनन्तरम् उत्तरार्धभागः, सामान्यप्रतिपत्तिपूर्वकमियं दारेषु दृश्या त्वया. राजानो बहुवल्लभाः इति उच्यते, राज्ञां पूर्वं पत्न्यः नैकाः भवन्ति स्म इति प्रयोगः. तत्र दारेषु दृश्या त्वया, दारेषु तेषु दारेषु, अत्र दारशब्दः पुंसि एव प्रयोक्तव्यः, बहुवचने एव प्रयोक्तव्यः. दारेषु तेषु पत्नीजनेषु इयं सामान्यप्रतिपत्तिपूर्वकम् इयं द्रष्टव्या. सामान्यप्रतिपत्तिः इति प्रयोगः अत्यन्तं सरसः अस्ति. सामान्यप्रतिपत्तिः इत्यत्र प्रतिपत्तिः नाम तिळुवळिके, ज्ञानमिति वयं प्रयुञ्ज्महे. सामान्यप्रतिपत्त्या इयं दृश्यतामिति, अत्यन्तं पट्टमहिषी, महाराज्ञी, सम्राज्ञी तथा इयं द्रष्टव्या इति अपेक्षा तेन न कृता. इयमपि काचन स्त्री, इयमपि काचित् दारेषु अन्यतमा वर्तते, पत्नीषु अन्यतमा वर्तते, तथा इयं भवता परिग्राह्या इति एकः अर्थः. इतोपि सा इति पदविभागः क्रियते चेत् मान्यप्रतिपत्तिपूर्वकम् इति श्लेषालङ्कारः, सभङ्गश्लेषः शक्यते. नाम कथम् इत्युक्ते मान्यप्रतिपत्तिपूर्वकं नाम सः स्वयं दुष्यन्तः चक्रवर्ती आस्थानभूषणो भवति. मान्यप्रतिपत्तिः तस्य शोभायै भवति. मान्यप्रतिपत्तिपूर्वकम् इयम् अथवा सा भवता दारेषु दृश्या, मान्या प्रतिपत्तिः सा स्यात्, कर्मधारयसमासः. तथा स्वारस्यम्, इतोपि एकं स्वारस्यमस्ति, सा मा अन्यप्रतिपत्तिपूर्वकम् इति श्लेषालङ्कारः शक्यते.
अत्र मा इत्युक्ते लक्ष्मी भवति खलु, लक्ष्मी लक्ष्मी इव इवन् इयं दृश्यताम् इत्येकः अर्थः शक्यते. अथवा मा अन्यप्रतिपत्तिपूर्वकम् इयं कापि किम् अकुलस्त्री दुष्टा स्त्री एवम् अन्यप्रतिपत्तिपूर्वकम् इयं मा दृश्या, मा इति दृश्य इत्यनेन सह तदा अन्वयः भवति. मा अन्यप्रतिपत्तिपूर्वकम् इय दृश्या इयम् इति तथापि अर्थः शक्यः. एवम् अर्थस्वारस्यम् अत्र विहितं वर्तते. सा शकुन्तला त्वया सामान्यप्रतिपत्तिपूर्वकं दृश्यताम् अथवा मान्यप्रतिपत्तिपूर्वकं वा दृश्यताम् अथवा मान्यप्रतिपत्तिकं, मा नाम रमा, रमा मङ्गलदेव तथा वा दृश्यताम्, परन्तु अन्यप्रतिपत्तिपूर्वकम् इयं नैव दृश्यताम् इति निवेद्यते श्रीमता काश्यपेन राज्ञा राजा. एवं भाग्यायत्तमतः परं न खलु तद्वाच्यं वधूबन्धुभिः. काश्यपः स्वयं वधूबन्धुः सन् कथयति भाग्यायत्तमतः परम्. एतावद् अस्माभिः निवेद्यते, वयं वधूबान्धवाः स्मः, अस्माभिः एतावदेव निवेदनीयम् एतस्यै पट्टमहिषीस्थानं वा महासम्राज्ञि सम्राज्ञिस्थानम् इत्यादिकं दातव्यमिति अपेक्षा न कृता. तत्सर्वं यत्किञ्चन आयातु, तत्सर्वमपि भाग्यायत्तम्. अतः परं तद् वधूबन्धुभिः न वाच्यं, वधूबन्धुभिः तत्सर्वं न वक्तव्यं, तत्सर्वं न वक्तव्यं नाम तद् असाधु भवति इत्यर्थः. भाग्यायत्तं, यत्किमपि अन्यद् आयत्तं चेत् तत्सर्वं भाग्येन फलति, भाग्यं फलति सर्वत्र इतिवत् भाग्यायत्तं भवति इति सन्देशं सः पर्यवसाययति. अनन्तरं शाङ्करवः कथयति गृहीतः सन्देशः इति. सः सन्देशः तेन गृहीतः. इतः परं चतुर्थः श्लोकः, श्लोकशब्दः अत्र प्रयुक्तः अस्ति, श्लोकचतुष्टयं, तत्र चतुर्थः श्लोकः. शुश्रूषस्व गुरून् कुरु प्रियसखी इति श्लोकः, अयमेव श्लोकः. तस्य श्लोकस्य उपक्रान्तेः पूर्वं गृहीतः सन्देशः इत्यस्ति खलु. आमां, ततः परं शकुन्तलां प्रति कथयति काश्यपः, वत्से त्वम् इदानीम् अनुशासनीयासि, इदं कर्तव्यम् अवगन्तव्यम् इदानीन्तनैः अस्माभिः जनैः. त्वम् इदानीम् अनुशासनीयासि, पश्य वनौकसोऽपि सन्तः लौकिकज्ञा वयम्. वयम् अरण्ये स्याम, अरण्ये भवेम, परन्तु लौकिकज्ञाः वयं भवेम. नाम राजगृहे भवत्या कथं वर्तितव्यं, कथं पतिः परिपालनीया, पतिना पत्या साकम् अन्ये जनाः यदा भवन्ति तदा भवत्या कथं वर्तितव्यम्, एतत् सर्वं लौकिकज्ञानम् अस्माकं वर्तते. वनौकसोऽपि वयं, वनौकसोऽपि सन्तः वयं लौकिकज्ञाः वर्तामहे. इदानीं त्वम् अनुशासनीयासि, अतः इदं पद्यम् अस्माभिः उच्चार्यते. शुश्रूषस्व गुरून् तत्र सा त्वमितः पतिकुलं प्राप्य, इतः पतिकुलं प्राप्य इत्युक्ते जन्मकुलम्, इतः जन्मकुलं किमिति न ज्ञायते. सा परभृता शकुन्तला अत्र आश्रमे तावत् पोषिता, पतिकुलं प्राप्य इतः परं कथं वर्तस्व इत्युक्ते एवं वर्तस्व इति सः आदिशति. पूर्वं पतिम् आदिदेश काश्यपः, इदानीं वधूम् आदिशति. शुश्रूषस्व गुरून् कुरु प्रियसखी वृत्तिं सपत्नी जने. भर्तुर्विप्रकृतापि रोषणतया मास्म प्रतीपङ्गमः. भूयिष्ठं भव दक्षिणा परिजने, भाग्येष्वनुत्सेकिनि यान्त्येवं गृहिणीपदं युवतयः, वामाः कुलस्याधम आधयः इति. अत्र अस्य श्लोकस्य वैशिष्ट्यं, विधयः कतिचन सन्ति, निषेधाः कतिचन सन्ति. वधू पतिगृहे कथं वर्तेत इत्यत्र कतिचन विधयः अत्र प्रोक्ताः, निषेधश्च प्रोक्ताः. अत्र अन्तिमपादम् आदौ कथयामि. यान्त्येवं गृहिणीपदं युवतयः इत्यत्र गृहिणीस्थानं, मनयोडति इति उच्यते किल, गृहिणीपदम् एवमेव न प्राप्नुवन्ति, एवम् आचर्यते चेत् प्राप्नुवन्ति. गरति, मनेगे गरति आगबेकु इति कथनमस्ति. गृहिणीपदम् एवमेव न प्राप्यते, एवम् आचरितं चेत् प्राप्यते इति अत्र कथ्यते. तत् किञ्चन श्रेष्ठं स्थानं. पदशब्दस्य बहवः अर्थाः सन्ति. अत्र पदशब्दः स्थानम् इत्यर्थे प्रयुक्तः.
प्रयुक्तः तत्र गृहिणीपदं प्राप्तव्यं चेत् कथम् अस्माभिः आचरणीयम् इति. अत्र शकुन्तला यद्यपि निमित्तं वयम् उद्दिष्टाः इदानीन्तनाः युवतयः उद्दिष्टाः तदवगम्यते. शुश्रूषस्व गुरून् राजगृहं चेत् गुरवः बहवः भवन्ति गुरुजनाः ते सेवनीयाः इत्यर्थः. शुश्रूषस्व गुरून् विधिः एषः प्रथमः. अनन्तरं कुरु प्रियसखी वृत्तिं सपत्नीजने, सपत्नीजने प्रियसखी वृत्तिं कुरु द्वितीयं. तदनन्तरं तृतीयं भर्तुर्विप्रकृतापि रोषणतया मास्म प्रतीपङ्गमः अयं निषेधः एवं न करोतु इति उच्यते विप्रकृतापि. तदनन्तरं भूयिष्ठं भव दक्षिणा परिजने विधिः एषः. परिजने दक्षिणा भूयिष्ठं भव एवम्. अनन्तरं भाग्येष्वनुत्सेकिनी एषः निषेधः, निषेधः निषेधपरकम् एतद् वाक्यं वर्तते. एतावदाचर्यताम् इति निवेद्यते. गुरूणां शुश्रूषा कर्तव्या. शुश्रूषा इत्युक्ते अत्र विशेषतः अर्थद्वयमस्ति. श्रु इत्युक्ते शृणोति इत्यपि इत्यस्य अर्थः इत्योपि इत्येषोपि अर्थः इत्येषापि अर्थः शक्यः. अनन्तरं सेवा इत्यपि अर्थः शक्यः. ज्येष्ठाः श्रोतव्याः इत्यस्य कः अर्थः? तेषाम् अनुभवाः श्रोतव्याः, तेषां जीवनसन्देशाः श्रोतव्याः इत्याद्यर्थः. अनन्तरं ते सेवनीयाः इत्यपि श्रुधातोः अर्थद्वयं भवति. अनन्तरम् अत्र आत्मनेपदप्रयोगः भवति. शृणोति इति अत्र किञ्चित् व्याकरणस्वारस्यं, स्वारस्यम् इति कारणतः व्याकरणविशेषतां विशेषं कथयामि. तत्र ज्ञास्मृश्रु दृशां सन्नः इति किञ्चन सूत्रमस्ति. ज्ञाधातोः जानाति, शृणोति, पश्यति, इतोपि एकं क्रियापदम् आहत्य चत्वारि क्रियापदानि सन्ति. एतानि क्रियापदानि परस्मैपदक्रियापदानि सन्ति. एतेषां सन्नन्तः सन् प्रत्ययः यदा विहितः भवति एते तदा आत्मनेपदिनः भवन्ति इति. जानाति जिज्ञासते, पश्यति दिदृक्षते, अनन्तरं शृणोति शुश्रूषते. अत्र शुश्रूषस्व इति लोट्लकारे मध्यमपुरुषे एकवचनप्रयोगः कृतः. अनन्तरं इतोपि सुस्मूर्षते इति कोऽपि प्रयोगः स्यात्. एवम् अत्र स्वारस्यं किम् इत्युक्ते ज्ञानसामान्याः अत्र क्रियाः सन्ति. एते नाम इच्छया यदा प्रयुज्यन्ते तदा आत्मने हितं जनयन्ति. अतः अत्र आत्मनेपदप्रयोगः करणीयः इति स्वारस्यम्. एवम् अत्रापि गुरवः सेवनीयाः, गुरवः श्रोतव्याः इति अर्थद्वयात्मकं वाक्यम् एकेन क्रियापदेन संस्वारस्यगर्भितेन वाक्येन अत्र कालिदासेन विहितम्. अनन्तरं कुरु प्रियसखी वृत्तिं सपत्नी जने. राजानो बहुवल्लभाः इत्युक्तं, पत्न्यः अधिकाः राज्ञः भवन्ति. तासु पत्नीषु अथवा तेषु दारेषु प्रियसखी वृत्तिम्, उत्तमतया सखी वृत्तिं, सख्यं हितं यद् वर्तनं भवति तादृशं वर्तनं करोतु, सखी वृत्तिं करोतु. अनन्तरम् इदानीं निषेधः, किं न करोतु इत्युक्ते भर्तुर्विप्रकृतापि रोषणतया मास्म प्रतीपङ्गमः. कदाचित् भर्ता कुपितः भवति. सः न केवलं भर्ता, सः देशस्य राजा वर्तते. तस्य कोपस्य हेतवः, कोपस्य स्थानानि बहूनि सन्ति, निदानानि बहूनि सन्ति. कोपः सहजतया समायाति, स च पुमान्, पुंसां तथा कोपस्य कारणानि अपि बहूनि भवितुम् अर्हन्ति. भर्तुः विप्रकृता अपि, प्रकृतेः विगतः चेदपि भर्ता, विप्रकृतापि रोषणतया कोपतया प्रतीपं, स्वयं भवती अपि कुपिता मा भूयात् इति, मा भवतु इति. प्रतीपं, भवती अपि अनुक्षणं कुपिता मा भवतु इति अत्र कथ्यते. रोषणतया अनुक्षणम् अपचारः न करणीयः, अथवा अनुक्षणम् आशु प्रतिस्पन्दः, इमिडियेट् रियाक्षन् तदपि न दातव्यं, न कर्तव्यम् इति अत्र आदेशः काश्यपस्य पुत्रीं प्रति. तदर्थं ततः परं भूयिष्ठं भव दक्षिणा परिजने भाग्येष्वनुत्सेकिनी. अत्र परिजने नाम ये परिवारजनाः भवन्ति, तेषु भूयिष्ठं दक्षिणा भव. राज्ञः दक्षिणे सा दक्षिणा नाम दाक्षिण्यवशा भव इत्यर्थे सः भूयिष्ठं, सा
ಹೆಚ್ಚುಗಾರಿಕೆ ಉಳ್ಳವಳು, ಗಳಿಸಿಕೊಳ್ಳುವುದು ಇತಿ ವದಂತಿ ಖಲು ತತ್ ಸ್ಥಾನಂ ತಥಾ ಭೂಯಿಷ್ಠಂ ದಕ್ಷಿಣಾ ಭವ ಇತಿ ಅತ್ರ ಆದೇಶ. ಭಾಗ್ಯೇಶ್ವನುತ್ಸೇಕಿನಿ ಇತ್ಯಸ್ತಿ. ಭಾಗ್ಯೇಶು ನಾಮ ಯದಾ ಶ್ರೀಃ ಸಂಪದಾಯಾತಿ ಯದಾ ಚ ಪದಂ ಅಧಿಕಾರಃ ಧನಂ ಏತತ್ ಸರ್ವಂ ಸಮಾಯಾತಿ ತದವಸರೆ ಅನುತ್ಸೇಕಿನಿ ಭವ ಇತಿ ಉಚ್ಯತೆ. ನಮ ತದಾ ಅಹಂಕಾರಃ ನ ಶೋಭತೆ. ತಾದೃಶ ಸಂದರ್ಭೆ ಶಾಂತಿಃ ಕ್ಷಾಂತಿಃ ದಮನಂ ಶಮಃ ಏತಾದೃಶಂ ಶೋಭತೆ. ಅತಸ್ತಾವತ್ ಭಾಗ್ಯೇ ಸತಿ ಸಮಾಯಾತೆ ಅಹಂಕಾರೇಣ ನ ವರ್ತೇಥಾಃ ತ್ವಂ ಇತಿ ಅತ್ರ ನಿರ್ದೇಶಃ ಕ್ರಿಯತೆ. ನಿಷೇಧಪರಕ ಸೂಚನಾ ಆದೇಶಃ. ಅನಂತರಂ ಯಾಂತ್ಯೇವಂ ಗೃಹಿಣೀ ಪದಂ ಯುವತಯಃ ಇತಿ ಪ್ರಯೋಗಃ. ಏವಂ ಗೃಹಿಣೀ ಪದಂ, ಏವಂ ಸದ್ಗೃಹಿಣೀ ಪದಂ ಯುವತಯಃ, ಯಾಃ ಸ್ತ್ರೀಯಃ ಭವಂತಿ ತಾಃ ಪ್ರಾಪ್ನುವಂತಿ ಇತಿ. ಅನಂತರಂ ವಾಮಾಃ ಕುಲಸ್ಯಾಧಯಃ, ಅತ್ರ ವಾಮಾಃ ಇತಿ ಶಬ್ದಃ ಪ್ರಯುಕ್ತಃ ಅಸ್ತಿ. ಏವಂ ಜೀವ್ಯತೆ ಚೇತ್ ಗೃಹಿಣೀ ಪದಂ ಯುವತಯಃ ಯಾಂತಿ, ನ ಜೀವ್ಯತೆ ಚೇತ್ ವಾಮಾಃ ವಿಪರೀತಾಃ ಯಾಃ ಭವಂತಿ ತಾಃ ಕುಲಸ್ಯ ಆಧಯಃ. ಕುಲಸ್ಯ ಇತ್ಯುಕ್ತೆ ಪತಿಕುಲಸ್ಯ ಪುನಃ ಪಿತೃಕುಲಸ್ಯ ಚ ಆಧಯಃ ಭವಂತಿ ಇತಿ. ಆಧಿಶಬ್ದಃ ವ್ಯಾಧಿಶಬ್ದಃ ಏವಂ ಶಬ್ದದ್ವಯಮಸ್ತಿ. ದೈಹಿಕ ರೋಗಃ ವ್ಯಾಧಿಃ ಇತಿ, ಮಾನಸಿಕ ರೋಗಃ ಆಧಿಃ ಇತಿ ಕಥ್ಯತೆ. ಏವಂ ಯಾಃ ಏವಂ ವಾಮಃ ನಾಮ ವಾಮ ಮಾರ್ಗಂ ಗತಃ ಇತ್ಯರ್ಥಃ. ಏಕಃ ಅರ್ಥಃ ಸುಂದರ್ಯಃ ಇತಿ, ಕೇವಲಂ ಸುಂದರ್ಯಃ ಇತ್ಯರ್ಥಃ. ತಥಾ ತಾದೃಶ್ಯಃ ವಾಮಃ ಯದಿ ಭವಂತಿ ಏವಂ ಏತತ್ ಸರ್ವಂ ನಾಚರಂತಿ ಚೇತ್ ಕುಲಸ್ಯ ಪಿತೃಕುಲಸ್ಯ ಜಾತಕುಲಸ್ಯ ಪುನಃ ಪ್ರಾಪ್ತಕುಲಸ್ಯ ಕುಲಪ್ರಾಪ್ತಸ್ಯ ಚ ಪತಿಕುಲಸ್ಯ ಚ ಆಧಯಃ. ಮಾನಸಿಕ ರೋಗಾಃ ಭವಂತಿ, ನಮ್ಮ ತಲೆನೋವು ಇತಿ ಪ್ರಯೋಗಃ ಕ್ರಿಯತೆ ಖಲು, ತಥಾ ತಾಃ ಭವಂತಿ. ಅತಃ ಏತತ್ ಸರ್ವಂ ಆಚರಣೀಯಂ, ಏತಾದೃಶಂ ನಾಚರಣೀಯಂ ಇತಿ ವಿಧಿಮುಖೇನ ನಿಷೇಧಮುಖೇನ ಚ ಅತ್ರ ಉಪದೇಶಃ ಕೃತಃ. ಅತ್ರ ವಿಶೇಷತಃ ಶಾಸ್ತ್ರೇಷು ನ ಕೇವಲಂ ಪ್ರವೃತ್ತಿಃ ನಿವೃತ್ತಿರಪಿ ಬೋಧ್ಯತೆ. ಏವಂ ಪ್ರವರ್ತನೀಯಂ ಇತಿ ವಿಧಿವಾಕ್ಯೈಃ, ಏವಂ ನ ಪ್ರವರ್ತನೀಯಂ ಇತಿ ನಿಷೇಧಮುಖೈಃ ವಾಕ್ಯೈಃ ಬೋಧ್ಯತೆ. ತತ್ ಸರ್ವಂ ಅತ್ರ ವಿಚಾರಿತಮಸ್ತಿ. ಸಾಮಾನ್ಯತಃ ಅತ್ರ ಪ್ರಥಮ ಪದ್ಯೇನ ಸ್ವಾತ್ಮನಃ ಶಕುಂತಲಯಾ ಸಹ ಸಂಬಂಧಃ, ದ್ವಿತೀಯ ಪದ್ಯೇನ ಪ್ರಕೃತ್ಯಾ ಸಹ ಶಕುಂತಲಾಯಾಃ ಆಶ್ರಮಸ್ಯ ಚ ಸಂಬಂಧಃ, ತೃತೀಯ ಪದ್ಯೇ ಭರ್ತೃ ಸಂದೇಶಃ. ಅತ್ರ ವೈಶಿಷ್ಟ್ಯಂ ನಾಮ ಸ್ವಯಂ ತತ್ತಾದೃಶಂ ಜೀವನಂ ಆಶ್ರಮೇ ಸಹ ಕರೋತಿ ಇತಿ ಕಾರಣತಃ ಕಾಶ್ಯಪಃ ಭರ್ತಾರಮಪಿ ರಾಜಾನಮಪಿ ಆದೇಷ್ಟುಂ ಸಹ ಶಕ್ನೋತಿ. ಅತ್ರ ರಾಜಾನಮಪಿ ಸಹ ಆದೇಷ್ಟುಂ ಋಷಿತ್ವೇನ ಶಕ್ನೋತಿ. ಅನಂತರಂ ಅತ್ರ ವಧ್ವಾಃ ಪೋಷಿತ ಪಿತ ಪೋಷಕ ಇತಿ ಕಾರಣತಃ ಪಿತೃಸ್ಥಾನೀಯ ಇತಿ ಕಾರಣತಃ ಏವಂ ವಧೂಪರತಯ ವಧ್ವಾಃ ಭರ್ತಾ ಇತಿ ಕಾರಣತಃ ಇತೋಪಿ ಸಹ ಆದೇಷ್ಟುಂ ಅರ್ಹತಿ ಇತಿ ತೃತೀಯ ಪದ್ಯಸ್ಯ ವೈಶಿಷ್ಟ್ಯಂ. ತದನಂತರಂ ಅತ್ರ ಶಕುಂತಲಾಯಾಃ ವಧೂಪದೇಶಃ ಇತಿ ಚತುರ್ಥ ಪದ್ಯಂ ವರ್ತತೆ. ಅತ್ರ ಸ್ವಯಂ ಪದ್ಯಂ ಪ್ರಥಮಸ್ಯ ಪ್ರಥಮ ಪದ್ಯಂ ದ್ವಿತೀಯ ಪದ್ಯಂ ಯತ್ಕಿಮಪಿ ಪದ್ಯಂ ಸ್ಯಾತ್ ಅತ್ರ ಸರ್ವಸ್ಯಾಪಿ ಪದ್ಯಸ್ಯ ಅಂತರಂಗಂ ಶಕುಂತಲಾ ವರ್ತತೆ ಇತಿ ಅತ್ರ ವೈಶಿಷ್ಟ್ಯಮಸ್ತಿ. ಏವಂ ಕಾವ್ಯಸ್ವಾರಸ್ಯಂ ಕಾವ್ಯಸೌಂದರ್ಯಂ ಅಸ್ಮಾನ್ ಸರ್ವದಾಪಿ ಲೋಕಾಂತರಂ ನಯತಿ ಇತಿ ನಯತಿ ಇತಿ ವಿಶೇಷಃ. ಏತಾವತಾ ಅಹಂ ಸಮೇಭ್ಯಃ ಶ್ರೋತೃಭ್ಯಃ ಧನ್ಯವಾದಾನ್ ಸಮರ್ಪ್ಯ ವಿರಮಾಮಿ. ಪ್ರಣಾಮಃ. ಪ್ರಶ್ನಾಃ ಪ್ರಶ್ನುಮ್ ಅರ್ಹಂತಿ ವಾ? ಆಮಾಮಾಮ್, ಏಕೇಪಿ ಏಕೇಪಿ. ಮಮ ಕಶ್ಚಿತ್ ಪ್ರಶ್ನಃ ಪ್ರಥಮ ಕೃಪಯಾ ಸ್ವೀಕ್ರಿಯತಾಂ. ಅತ್ರ ಏತೇ ಏವ ಶ್ಲೋಕಾಃ ಕಥಂ ಚೀಯಂತೆ ಇತಿ ತತ್ರ ಕಿಮಪಿ ಯುಕ್ತಿಃ ಕಾಪಿ ಯುಕ್ತಿರಸ್ತಿ ವಾ? ನಮ ಪರಂಪರಾತಃ ಆಗತಃ ಇತಿ ಶ್ಲೋಕಃ ಇತಿ ಏಕಂ. ದ್ವಿತೀಯಂ ಕಾಶ್ಯಪೇನೈವ ಉಕ್ತಾಃ ಸಂತಿ ಕಣ್ವ ಮಹರ್ಷಿಣಾ ಇವ. ಪುನಃ ಚತ್ವಾರಃ ಅಪಿ ಶ್ಲೋಕಃ ಶಾರ್ದೂಲ ವಿಕ್ರೀಡಿತೇನೈವ ಉಕ್ತಾಃ ಸಂತಿ. ಅಪಿ ಚ ಭವತಾ ಯದುಕ್ತಂ ಸರ್ವೇಷ್ವಪಿ ಏತೇಷು ಶ್ಲೋಕೇಷು ಶಕುಂತಲಾ ಇವ ಆತ್ಮಾ ಇತಿ. ಅಂತರಂಗಮಸ್ತಿ ಸತ್ಯಂ. ನ ಇದೋಪಿ ಅನ್ಯ ಪದ್ಯೇಷು ಅಪಿ ಶಕುಂತಲಾ ಅಂತರಂಗಮಸ್ತಿ, ಪರಂತು ವಿಶೇಷತಃ ಏವಂ ಶಕುಂತಲಾಯಾಃ ಅತ್ಯಂತಂ
सम्बन्धः यैः सह वर्तते, पतिना सह पत्या सह सम्बन्धः विशिष्टः वधूनां भवति, प्रकृत्या सह सम्बन्धः, अनन्तरं यद्गृहं पुष्णाति तेन गृहेण सह अथवा आश्रमेण सह सम्बन्धः भवति, अनन्तरं इतः परं गृहिणीपदं प्राप्तव्यं चेत् तत्र कथं स्यात् इति एतत् चतुष्टयमपि अत्र विशेषतः वर्तते. तर्हि एतैः चतुर्भिः श्लोकैः सम्पूर्णस्य अङ्कस्य स्वारस्यं ज्ञातुं शक्यते इत्यपि वा? अङ्कस्य इतोपि कतिचन पद्यानि सन्ति. अत्र चतुर्षु श्लोकेषु दुर्वासप्रसङ्गः किञ्चिदपि नायातः. अन्ते अर्थो हि कन्या परकीय एव तामद्य सम्प्रेष्य परगृहीतुः इत्यपि पद्यं किञ्चन स्वरसमस्ति. अन्येपि तत्र हरिणस्य प्रसङ्गः अस्ति, नव इत्यादि प्रसङ्गाः बहवः सन्ति, ते सर्वेपि अत्र नायाताः भवन्ति. परन्तु शकुन्तलायाः पतिगृहप्रेषण अङ्कः इत्येव मन्यते चेत् तस्य प्राप्तव्यम् इतः प्राप्तं भवति. अस्तु, अन्ये प्रष्टुमर्हन्ति. मम एकः प्रश्नः अस्ति. आमां प्रष्टुमर्हामि किम्? स्वागतं स्वागतं. रङ्गः इति नाम जानाति, जानामि चेत् वदिष्यामि, नास्ति चेत्. आं स्पर्शनवर्य रङ्ग रङ्ग एव. अहं द्वितीयश्लोके युष्मासु युष्मासु अपीतेषु इत्यस्ति. सति सप्तमी प्रयोगः. अपीतम् इति तु कर्मणि तान्तं पदं किल, कथमत्र कर्तरि प्रयुक्तं दृश्यते? एकक्षणम् एकक्षणम्. अत्र जलं पीतं भवति, न तु न तत्प्रत्ययः धातुसम्बन्धे प्रत्ययः इत्यस्ति. तत्र युष्मासु अपीतेषु इत्यत्र शक्यते. आमाम् इत्येव तात्पर्यम् अपीतेषु. आमामां युष्मासु जलम् अपीतेषु इति अत्र स्वीकर्तव्यम्. परन्तु युष्मासु अपीतवत्सु सत्सु इति स्यादिति खलु, जलम् एव पीतं भवति किल, न तु तरवः पीताः न भवन्ति. सकर्मकधातुः इत्यपि कारणतः कर्तरि तप्रत्ययः चिन्तनीयः एव अत्र. अकर्मकधातुश्चेत् हसितेषु इत्यादि चेत् चिन्ता एव नास्ति तत्र. पुनः अत्र अन्यदेकं चिन्तयितुं शक्यते, परन्तु अयं गत्यर्थकधातुरपि नास्ति. गत्यर्थकधातवः अकर्मकधातवश्चेत् एवं कर्तरि तप्रत्ययः शक्यः, परन्तु अत्र च इदं तु तत्र अन्यः तस्य कालिदासस्य अन्यः एकः प्रयोगः वर्तते रघुवंशे, पीतप्रतिबद्धवत्स इति. तत्रापि पीतप्रतिबद्धवत्सामिति यशोधनो धेनुमृषेर्ममोच इति द्वितीयसर्गे द्वितीयसर्गे वर्तते. तत्रापि एवमेव पीतम् इति कर्तरि प्रयोगः कृतः. बहुव्रीहि समासः तत्र सम्यक् अस्ति खलु, पीतप्रतिजायापतिग्राहितगन्धमाल्यां पीतप्रतिबद्धवत्सा वत्स एव प्रतिबद्धा तत्र वत्सा प्रतिबद्धा वत्सापीता वत्सापीता तु न एवं न सङ्गच्छते इति. इदं स्थलमहं पुनः परिशील्य वदिष्यामि, विशेषतः व्याख्यानादिषु अस्ति वा इति. सम्यक्. अन्ये प्रश्नाः? तत्र वाम इत्यत्र कश्चित् लघु प्रश्नः. वाम इत्यत्र केवलं सौन्दर्यम् इति भवता किमपि तत्र निगदितं, किन्तु तस्य विवरणं न दत्तं, केवलम् इति किमर्थम्? केवलं सुन्दर्यः भवन्ति, केवलं सुन्दर्यः भवन्ति, बुद्धिः अथवा विवेकः न भवति चेत् तत्र तादृशं सौन्दर्यं वक्तुं वामः इति प्रयोगः स्यात् वा इति चिन्तयामि. अनन्तरं वाममार्ग इतोपि अस्मिन् पद्ये वैशिष्ट्यम् अहं विस्मृतवान्, दक्षिणा इति तृतीयपादे वाम इति अन्तिमपादे च वर्तते,
दक्षिणा भव वामा वामाः वामाकुलस्याधयः इत्युक्ते वामा न भव मा भूः इति दक्षिणा इति शब्दोऽपि अस्ति वाम इति शब्दोऽपि अत्र पद्ये अस्ति परन्तु अर्थान्तरं तत्र दक्षिणा भव वामा मा भव इति वामकुलस्याधयः इत्यनेन मा भूः इति अर्थः यः शब्दकोशे अहम् इदानीमेव अपश्यम् वामाः इत्यस्य अर्थान्तरम् एकमस्ति निषेधिताः इति अतः प्रायः निषिद्धाः इति अस्ति निषिद्धाः अथवा निषेधिताः कार्याः इति अतः प्रायः तस्मिन् मते भवेत् वधू अपेक्षिता नाम स्त्री अत्र गृह्यते विशेषणत्वेन सः प्रत्ययः शक्यः सा सुन्दरी काचन वाममार्गं गता काचन स्त्री या काचन स्यात् सा कुलस्य आधिः इति अर्थः सुन्दरं दक्षिणा इति तत्र पत्नी यज्ञसंयोग क्षम्यताम् आमामां पत्युर्नो यज्ञसंयोगे इति पाणिनेः सूत्रं तत्र दक्षिणा इति तत्र यज्ञे तत्र रघुवंशे दिलीपस्य दक्षिणा इव आसीत् इति तत् स्मर्यते भवतु राघव सुदक्षिणायाः एव सुदक्षिणायाः विषये आमाम् आमां तत् स्मर्यते राघवप्रसाद् महोदय धन्यवादः महोदय मम प्रश्नः एकमस्ति तत्र शब्दार्थरूपेण अरण्यौकसः इति कश्चन शब्दः षष्ट्यन्तं पदं मम अरण्यौकसः इति तत्र स्वीकर्तव्यं अरण्ये भवः इत्यर्थे अरण्यौकाः अथवा वनौकाः इति प्रयोगः क्रियते अस्तु फारेस्ट् ड्वेलर् इत्यर्थः रामायणे वानरेभ्यः एवम् उच्यते खलु वानरानुद्दिश्य अस्तु उमामहेश्वरमहोदयस्य हेङ्ग् अभवत् कनेक्षन् किमपि नेट्वर्क् क्लेशः स्यात् अस्तु उमामहेश्वरमहोदय धन्यवादाः अस्माकं सर्वेषाम्